नारायणीयम् रुक्मिणीपत्रिका श्लोकङ्गल् टु बी चाण्टर्ड् बिफोर् दशकम् सेवेण्टि ऐट् श्रुत्वा गुणान् भुवन सुन्दर ते निर्विश्य कर्णविवरैः हरतो रूपं दृशां दृशाम् तृषिमदाम् अखिलार्तलाभम् त्वय्यच्युदाविशति चित्तम तत्र बम्मे कात्वा मुगुन्तमहति कुलशीलरूप विद्यावयोद्रविनदामपि रात्मतुल्यम् धीरापदिम् कुलवदी नवृणीतकन्या काले नृसिंहनरलोग मनोभिरामम् तन्मे भवान् कलु वृतः पदिरङ्गजायाम् आत्मार्पितश्च भवतोऽत्र विभो विदेहि मावीरभागमभिमर्शतु चैत्य आराद् कोमा युवन्मृगपतेः बलिमम्बुजाक्षः दत्तनियम व्रत विप्र कुर्वच्चनादिपिरलम् भगवन् परेशः आराधितो यदि कदा ग्रजयेत्यपानीम् गृह्णातु सुदादयोन्ये। तमकोश शोभाविनित्वमजितोत् वहने विदर्पान् गुप्तस्य मेत्यभृदनाप दिभिः पिरीतः निर्मत्य चैतमगदेन्द्र फलम् प्रसह्य माम् राक्षसेन विदिनोत् वह वीर्यशुल्काम् अन्धः पुरादरशरीम् अनिहत्य बन्धुम् त्वामुहे कथमिति प्रवदाम्युपायम् पूर्वेत्युरस्ति महती कुलदेवि यात्रा यस्याम् बहिर्नववधूः गिरिजामुयात् यस्याम् कृपङ्गजरज स्नभनम् महान्तो वाञ्छन्त्युमापदिरिवात् मदमो बहत्यै यह्यम्बुजाक्षनलपेय भवत्प्रसादं जहाम्यसून्व्रत कृशान् शतजन्मपि स्यात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा